श्रीदुर्गायै नमः। अथ श्री महागौरी स्तोत्रम्। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं। पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्रे धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु। नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये। क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं। पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां। ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां ह्रीं बीजं मां हृदये क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो। श्वेते वृषे समारूढा श्वेताम्बरधरा शुचिः महागौरी शुभं दद्यान् महादेव प्रमोददा। ॐ नमो भगवते महागौरी वृषारूढे श्रीं ह्रीं क्लीं हुं फट् स्वाहा। वन्दे वाञ्छितकामार्थं चन्द्रार्धकृतशेखरां सिंहारूढां चतुर्भुजां महागौरीं यशस्विनीं पूर्णेन्दुनिभां गौरीं सोमवक्रस्थिताम् अष्टमदुर्गां त्रिनेत्रां वराभीतिकरां त्रिशूलडमरुधरां महागौरीं भजेऽहं। पटाम्बरपरिधानां मृदुहास्यां नानालङ्कारभूषितां मञ्जीरहारकेयूर किङ्किणीरत्नकुण्डलमण्डितां प्रफुल्लवदनां पल्लवाधरां कान्तकपोलां त्रैलोक्यमोहनीं कमनीयां लावण्यां मृडालां चन्दनगन्धलिप्तां सर्वसङ्कटहन्त्रे त्वं धनैश्वर्यप्रदायिनी ज्ञानदा चतुर्वेदमयी महागौरीं प्रणमाम्यहम्। सुखशान्तिदात्री धनधान्यप्रदायिनीं डमरुवादनप्रियां महागौरीं प्रणमाम्यहम्। त्रैलोक्यमङ्गला त्वं हि तापत्रयविनाशिनीं वरदा चैतन्यमयी महागौरीं प्रणमाम्यहम्। ओङ्कारः पातु शीर्षे मां, ह्रीं बीजं मां हृदये, क्लीं बीजं सदा पातु नभोग्रहो च पादयोः। ललाटकर्णौ हुं बीजं पातु महागौरी मां, नेत्रघ्राणौ कपोलचिबुकौ फट् पातु स्वाहा मां सर्ववदनो।